హాయ్ ఫ్రెండ్స్, నమస్తే. అమీర్పేటలోని కీర్తి అపార్ట్మెంట్స్లో అనగా మా కమ్యూనిటీలో శ్రీ సీతారాముల వారి కళ్యాణం అంగరంగ వైభవంగా జరిగిందండి. మీరు కూడా చూసి ఆనందిస్తారని ఈ వీడియోని షేర్ చేస్తున్నాను. సీతారాముల కళ్యాణంకి మా ఫ్లాట్స్లో అందరం కూడా ఈ విధంగా గోరింటాకు పెట్టుకున్నామండి. మన ఎఫ్జీ బ్లాగ్స్ వాళ్ళు సీతారాముల కళ్యాణం చేస్తున్నారు. ముహూర్తం 12 గంటలకి, కళ్యాణం స్టార్ట్ 10 గంటలకి. తర్వాత భోజనాలు కూడా ఉన్నాయి. మీరు మీ ఫ్యామిలీ మొత్తం తప్పకుండా రండి. नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायण परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्मतत्त्वं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्चगत् सर्वं दृश्यते श्रूयते विवा अंतर्बहिश्च पीड़ा परिहारोस्तु पूजा संकल्पयेत केवलः प्राग्भागे इन्द्रदिक्पालमहयं स्थाप्यं क्रियामि अस्मिन् होतार्षेषु असिकुसुकुं वा आयुष्यां यथोभं कालमालाकुलं भागिरिस्तस्याय तलं महतो सम्प्रतिकं शिलाभ्यस्ते सुचरकं सोऽध्वं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महालक्ष्मीर्विश्वाक्षर विश्वतोमुखः सोऽग्रभक्तिभजन् तिष्ठन्नाहारमधरः कविः तिर्यगोत्तमदस्यायैरस्मयस्तस्य सन्तता सन्तापयति स्मन्देहमापादतलमस्तकः तस्य मध्ये वन्यशिखामणीयोऽर्थः व्यवस्थितः नीलतो यदमध्यस्ताद्विद्युर्लेखे महास्वर नीवारसोकवद्भन्वे पीताभास्वश्च नूपमा तस्याशिखाया मध्ये परमात्मा व्यवस्थितः सब्रह्मस्य शिवस्य हरिस्वेन्द्रसूक्षरः परमस्मराट् योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति आयतनवान् भवति यो
आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायुरायतनं वेद आयतनवान् भवति आपो वै वायुरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असो वै तपन्नपामायतनम् आयतनवान् भवति यो मिश्यतपत आयतनं वेद आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति व्याप्य नारायणस्थितः अनन्तमव्ययं कविनं समुद्रेऽन्तं विश्वसंभवम् पद्मकोशप्रतीकासृता సీతారామచంద్ర కళ్యాణ మహోత్సవ సమయంలో రాముల వారికి సీతారాముల వారికి నమస్కరించినటువంటిది